पञ्चरात्रे प्रवक्तारं आद्यं नारायणं गुरुं शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये यस्यद्विरदवक्त्राद्याः पारिषद्याः परस्सतं विघ्नं निघ्नंति सततं विश्वक्सेनं तमाश्रये। अंदरू संकल्पमुद्रलो कूर्चोंडि। సంకల్ప విధానం తెలిసిన వారు సంకల్పాన్ని చేయండి, సంకల్ప విధానం తెలియని వారు అమ్మవారిని స్వామివారిని ప్రార్థన చేయండి। ఎల్లారూ సంకల్ప ముద్రలే వకాందుకోంగో, సంకల్ప విధానం తెలిజవా సంకల్పత పండుంగో, సంకల్ప విధానం తెలియాదవా తాయారియం పెరుమాళ్ళు ప్రార్థన పండుంగో। సర్వేషాం భక్తజనానాం క్షేమస్థైర్య విజయ వీర్య అభయ ఆయురారోగ్య ఐశ్వర్య అభివృద్ధ్యర్థం ధర్మార్థ కామ్యమోక్ష చతుర్విధ ఫలపురుషార్థ సిద్ధ్యర్థం రాజద్వారే సర్వకార్య అనుకూలత సిద్ధ్యర్థం ఆరోగ్య దృఢగాత్ర వజ్రశరీరాభివృద్ధ్యర్థం లోకక్షేమార్థం శ్రీ పద్మావతి శ్రీనివాస కృపాకటాక్ష సిద్ధ్యర్థం కళ్యాణ మహోత్సవం ఆచార్య ముఖేన అధ్యకరిష్యే సర్వం శ్రీ వెంకటేశార్పణమస్తు। గోవింద
मुनिः यप्पो दासपुनात्मा पुनन्तुमा देव जनाः पुनन्तु मनवो धिया पुनन्तु विश्व आयवः यादवेद पवित्रवते पवित्रेण पुनाहिमा शुक्रेण देवदीद्यते अग्ने क्रत्वा क्रतो गुम्रनो यत्ते पवित्रमर्चसि अग्ने विदधमन्तरा ब्रह्मदेन पुनीमहे भाभ्यां देवसवितः पवित्रेण सवेन च इदं ब्रह्म पुनीमहे ऐश्वदेवी पुनति देव्यागात् यस्यै बह्वे स्तनवो वेदपृष्ठाः तया मदन्तस्तधमाद्येषु वयज्ञस्यामुदयोरयीणां वै स्वानरो रश्मिभिर्मा पुनातो वातः प्राणेन शिरोमयो भोः या वा पृथिवी वै सावयोभिः दावरे यज्ञे मा पुनीतां बृहद्भिः सविधस्रिभिः परिषिष्ठैर्देवमन्वभिः अग्ने दक्षैः पुनाहिमा येन देवा अपुनता येनापो दिव्यङ्गसः येन दिव्येन ब्रह्मणा यप्पावमानिरध्येति ऋषिभिः सम्भतकं रसं सर्वकं सबोधमश्नाति सविदं मातरिश्वना पावमानैर्योध्येति ऋषिभिः सम्भतकं रसं तस्मै सरस्वती दुहे क्षीरकं सर्पिर्मधुदकं पावमाने स्वस्यजनेः सुदुघा हि वयस्वतेः ऋषिभिः सम्भृतोरसः ब्रह्मणे सुमृदकं हितं पावमानैर्दिशन्तु नः इमं लोकमथ अमं कामान् समर्थयन्तु नः देवैर्देवैः समाभृताः पावमाने स्वस्यजनेः सुदुघा हि घृतश्रुतः ऋषिभिः सम्भृतोरसः ब्रह्मणे सुमृदकं हितं येन देवा पवित्रेण आत्मानं पुनते सदा तेन सहस्रधारेण पावमान्यप्नन्तु मा प्राजापत्यं पवित्रं सदाद्यामकं हिरण्मयं तेन ब्रह्मविदो वयं होतं ब्रह्म पुनीमहे इन्द्रसुनीति सहमा पुनातु सोमस्वस्त्या वरुणः समीच्या नमो राजा ब्रह्मणाभिः पुनातु मा तद्वेदामोर्जयन्त्या पुनातु उद्भवस्वः तच्छञ्योरावृणीमहे कातुञ्यज्ञाय कातुञ्यज्ञपदये दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वञ्जिगातु भैरजं सन्नास्तद्विपदे सञ्चतुष्पदे ॐ शान्ति शान्ति शान्तिः। वामनः ते इन्द्रावरुणा इति इन्द्रावरुणाः सिद्धिगकुदिति सिद्धिगकुदि सिद्धिभ्रष्ट इति सिद्धिभ्रष्टः सिद्धिवसदिति सिद्धिवसदि ते ऐन्द्रावारहस्वत्या इति इन्द्रावारहस्वत्याः सिद्धिपादिति सिद्धिपाद् सिद्ध्योष्ठ इति सिद्धि ओष्ठा सिद्धिभ्रुरिति सिद्धिभ्रुः ते ऐन्द्रावैष्णवा इति इन्द्रावैष्णवाः तिस्रः सिद्धाः वसाः वैश्वकर्मण्य कर्मण्यः तिस्रः धात्रे पृषोदरा इति पृष उदराः ऐन्द्रापौष्णा इत्यैन्द्रापौष्णाः श्वेतललामा इति श्वेतललामाः तु पराः कर्णाः त्रयः यामाः सौम्याः त्रयः सुतिङ्गाः अग्नये यविष्ठाय त्रयः नकुलाः तिस्रः रोहिणीः द्रव्यैति त्रि अव्यहताः
पशूनां तिस्रः अरुणाः चौह्यै नित्यौह्यः ता रुद्राणां सोमैन्द्रा इति सोमा ऐन्द्राः बभ्रुललामा इति बभ्रुललामाः तु वराः शुण्ठाः त्रयः वैष्णवाः अधिलोदकन्ना इत्यधिलोदकन्नाः त्रयः विष्णवे उरुक्रमायेत्युरुक्रमाय लप्सुदिनः त्रयः विष्णवे उरुगायायेत्युरुगायाय पञ्चावीरिति पञ्च अवीः तिस्रः आदित्यानां त्रिवत्सा इति त्रिवत्साः तिस्रः अङ्गिरसा ऐन्द्रावैष्णवा इत्यैन्द्रावैष्णवाः गौरललामा इति गौरललामाः सुपराः इन्द्राय राज्ञे त्रयः सुधिपृष्ठा इति सुधिपृष्ठाः इन्द्रायाधिराजायेत्यधिराजाय त्रयः सिद्धिककुद इति सिद्धिककुदः इन्द्राय स्वराज्ञे इति स्वराज्ञे त्रयः सुधिभसद इति सुधिभसदः तिस्रः तुर्जौक्यः साध्यानां तिस्रः पट्टौक्यः विश्वेषां देवानाम् आग्नेन्द्राः कृष्णललामा इति कृष्णललामाः तु वराः अदित्यैत्रयः रोहितैता इति रोहिता एताः इन्द्राण्यैत्रयः कृष्णैता इति कृष्ण एताः कुह्वैत्रयः अरुणैता इत्यरुण एताः तिस्रः धेनवः रागायैत्रयः अनड्वाहः सुनीवाल्यै आग्नावैष्णवा इत्याग्नावैष्णवाः रोहितललामा इति रोहितललामाः तु वराः सौम्याः त्रयः पिशङ्गाः सोमाया राज्ञेत्रयः सारङ्गाः पार्जन्याः नभोरूपा इति नभः रूपाः तिस्रः अजाः मलहाः इन्द्राण्यै तिस्रः मेष्यः आदित्याः द्यावा पृथिव्या इति द्यावा पृथिव्याः मालङ्गाः तु वराः वारुणाः त्रयः कृष्णललामा इति कृष्णललामाः वरुणाय राज्ञे त्रयः रोहितललामा इति रोहितललामाः वरुणाय ऋषादस इति ऋष अदसे त्रयः अरुणललामा इत्यरुणललामाः शिल्पाः त्रयः वैश्वदेवा इति वैश्वदेवाः त्रयः प्रश्नयः सर्वदेवत्या इति सर्वदेवत्याः ऐन्द्रासुरा इत्यैन्द्रासुराः चेतललामा इति चेतललामाः तु वराः सोमाया स्वराज्ञे इति स्वराज्ञे नो वाह वित्तनः वाहौ अनट्वाहौ इन्द्राग्निभ्यामिति इन्द्राग्निभ्याम् ओजोदाभ्यामित्योजः ताभ्याम् उष्टारौ इन्द्राग्निभ्यामिति इन्द्राग्निभ्याम् बलदाभ्यामिति बल ताभ्याम् शिरवाहामिति शिरवाहौ अवि इति द्वैति धेनु इति भौमीति दिग्भ्यैति दिग्भ्यः वडवे इति द्वे इति धेनु इति भौमि इति वैराजी इति पुरुषि इति द्वे इति धेनु इति भौमि इति वायवे आरोहणवाहावित्यारोहणवाहौ अन्वाहौ वारुणि इति कृष्णे इति वसे इति अराड्यौ दिव्यौ ऋषभौ परिमरामिति परिमरौ एकादश प्रातः गव्याः बसवः येति लभ्यन्ते ये छगलः खल्माषः किगिधिभिः विदीगयः ते त्वाष्ट्राः सौरीः नव श्वेताः वसाः अनुबन्ध्या इत्यनुबन्ध्याः भवन्ति आग्नेयः ऐन्द्राग्नैत्यैन्द्र अग्नः अश्विनः ते विशालयूप इति विशालयूपे इति लभ्यन्ते ये पिशङ्गाः त्रयः वासन्ताः सारङ्गाः त्रयः ग्रैष्माः
प्रशन्तः त्रयः वार्षिकाः प्रश्नयाः त्रयः शारदाः प्रश्निसक्था त्रयः हैमन्तिकाः अवलिप्ता इत्यवालिप्ताः त्रयः शंशिराः संवत्सरायेतिसाम् वत्सराया निवक्षस इति निवक्षसहायः वै अयथा देवतमित्ययथा देवतम् अग्निं चिनोते एति देवताभ्या वृच्छते पवीयान् भवति यः यथा देवतमिति यथा देवतम् देवताभ्या एति वृच्छते वसीयान् भवति आग्नेया गायत्र्या प्रथमां चितिम् अभीति मृषेते दृष्टुभा द्वितीयां जगत्या तृतीयाम् अनुष्टुभेत्यनोस्तुभा चतुर्थीं पङ्क्त्या पञ्चमीं यथा देवतमिति यथा देवतम् एव अग्निं चिनुते न देवताभ्यः यदि वृच्छते वसीयान् भवति इडायै वै एषा विभक्तिरिति विभक्तिः वसवः इडा पशुभिरिति पशुभिजनम् चिनुते जः वै प्रजापतय इति प्रजापतये प्रतिप्रोच्यति प्रतिप्रोच्य अग्निं चिनोति नार्तिम् यति ऋच्छति अश्रौ अभितः दृष्टेतान् कृष्णः उत्तरदैत्युदुतरतः श्वेतः दक्षिणादौ आलभ्येत्य आलभ्य इष्टकाः एतत् वै प्रजापतेरिति प्रजापतेः रूपम् प्राजापत्यैति प्राजापत्यः श्वः साक्षादिति साक्षात् एव प्रजापतय इति प्रजापतय प्रतिप्रोच्यति प्रतिप्रोच्य अग्निं चिनोति न आर्तिं यति ऋच्छति यत् वै अह्नः रूपं यत् श्वेतः स्तः रात्र्यै कृष्णः एतत् अह्नः रूपं यत् इष्टकाः रात्र्यै पुरीशम् इष्टकाः उपधास्यन्नित्युपधास्यन् चैतम् अश्वम् अभीति मृषेति हिरण्यपात्रमिति हिरण्यपात्रं मधोः पूर्णं ददाति मधव्यः सानीति शौर्या चित्रवत्येति चित्रावत्या अवेति ईक्षते चित्रम् एव भवति मध्यन्दिने अश्वम् अवेति घ्रावयति असौ वै आदित्यः इन्द्रः एषः प्रजापतिरिति प्रजापतिः प्राजापत्यैति प्राजापत्यः अश्वः तम् एव साक्षादिति साक्षात् रुध्नोति त्वाम् अग्ने मृषभम् वेगिदानं पुनः युवानं जनयन्ने उपागामित्युपा आगाम् अस्तूरि नः गर्हभक्तानि दिगार्हभक्तानि सन्तोषेण नः ब्रह्मणा समिति शिशाधि बसवः वै एते यत् इष्टकाः चित्यां चित्यामिति चित्याम् चित्याम् ऋषभम् उपेति दधाति मिथुनम् एव अस्य तत् यज्ञे करोति प्रजननायेति प्राजननाय तस्मात् योथे योथ इति योथे योथे ऋषभः संवत्सरस्येति संवत्सरस्य प्रतिमामिति प्रतिमां यां त्वा रात्रि उपासत इत्युपा आसते प्रजामिति प्राजा सुवीरामिति सुवीरां कृत्वा विश्वम् आयुः वीति अश्नवत् प्राजापत्यामिति प्राजापत्याम् एताम् उपेति दधाति इयं वा एषा एकाष्टकेत्येक अष्टकायत् एव एकाष्टकायामित्येक अष्टकायाम् अन्नम् क्रियते तत् एव एतया अवेति रुन्धे एषा वै प्रजापतेरिति प्रजापतेः कामदुघेति कामदुघादया एव यजमानः अमस्मिन् लोके अग्निं दुहे येन देवाः ज्योतिषा ऊर्ध्वाः उदायन्नित्युत आयन् येन आदित्याः वसवः येन रुद्राः येन अङ्गिरसः महिमानम् आनसुः तेन येतु यजमानः स्वस्ति सुवर्गायेति सुमहागाय वै एषः लोकाय चीयते यत् अग्निः येन देवाः
ज्योतिषा ऊर्ध्वा उदयन निच्यतो आयन्ने इति उक्षमो समिति इन्द्रे इष्टका एवायता वेदि धत्ते एवानस्पत्या स्वर्गस्येति सुवाहकस्य लोकस्य समाच्यायति सं अस्ति सदायुधायेति सदा आयुधाया सदवीर्यायेति सदा वीर्याया सतोदय इति सदा ओदय ए अभिमातशाह इत्यभिमाते साहे संयाना सरदः अजितानेन्द्रः नेषत् अदिति दुरितानि दिदुहो इतानि विश्वा ते चत्वारः पथयः देवयाना इति देवायानाः अन्तरा या वा पृथिवी इति या वा पृथिवी मियन्तीति मियन्ति देशा यः अज्ञानिम् अजितिम् आवहादित्या आवहात् तस्मै नः देवाः परिति दत्ता इह सर्वे ग्रीष्मः हेमन्तः उत नः वसन्तः शरद् वर्षाः सुवितां नः अस्तु देशा ऋतूनां शतशारदानामिति शतशारदानां निवात इति निवाते येषाम् अभये श्यामाय दुवत्सरायति दुवत्सराय परिवत्सरायति परिवत्सराय संवत्सरायति संवत्सराय बृहद् नमः देशाम् वयम् सुमतौ यज्ञियानां ज्योग अजिताः अहदा श्यामा भद्रात् नः श्रेयः समिति अरैष्टा देवाः त्वया अवसेना समिति असि महि त्वा सह नः मयो भूरिति मयः भूः पितो इति येति विशस्वास कोकाय तनुवे एस्यो नः अज्ञानीः एताः वेति दधाति वै देवताः अपराजिता इत्यपराजिताः ताः एव प्रेतिविशति न एव जीयते ब्रह्मवादिन इति ब्रह्मवादिनः वदन्ति यत् अधमासा इत्यर्थमासाः मासाः ऋतवः संवत्सर इति सा मत्सरः वोषधीः पचन्ति अथाकस्मात् अन्याभ्यः देवताभ्यः आग्रयणं नेति उच्यते इति एताः हि तत् देवताः उदजयन्नित्यतो अजयन् यत् ऋतभ्यैत्यतोभ्यः निर्वपेदिति निःवपेत् देवताभ्यः समदमिति समदं दध्यात् आग्रयणं निरुप्येति निरुप्या एताः आहुतिरित्याहुतिः जुहोति अर्धमासानित्यर्धमासान् एव मासान् ऋतून् संवत्सरमिति संवत्सरं प्रीणाति न देवताभ्यः समदमिति समदं दधाति भद्रात् नः श्रेयः समिति अनीष्टा देवाः इति आहाहुता ज्यायेति हुता अध्याया यजमानस्य अपराभावायेत्यपराभावाय इन्द्रस्य वज्रः असि वार्त्रघ्न इति वार्त्रघ्नः तनूपा इति तनूपाः नः प्रतिश्वस इति प्रतिश्वसः यः नः पुरस्तात् दक्षिणतः पश्चात् तरत इत्युतो तरतः अघायुरित्यघायुः अभिदासतीत्यभिदासति एतं सः अस्मानं रच्छतु एवासुरा इति देव असुराः संयत्ता इति संयत्ताः आसन् ते असुराः दिग्भ्यैति दिग्भ्यः येति अबाधन्त तान् देवाः इष्वा च वज्रेण च अवेति अनुदन्त यत् वज्रिणीः उपदधातीत्युपदधाति इश्वा च इश्वा आच एव तद् वज्रेण च यजमानः भ्रातृव्यान् अवेति दीक्षो
ज्ञानप्रथमं मनस्तत्त्वजातविदधियाः अग्नेर्ज्योतिरेण चाञ्जया पृथिव्या अद्या भारते युक्तेन मनाथ वयं देवस्यातवितस्य वै स्वर्गे जाजशक्त्या युक्ता जातविद देवान्सुरजतो धिया दिवं प्रगज्योतिकरिषदस्याविद प्रसुपादितान् जते मनावत जन्जते दियो विप्राविप्रश्च प्रगतो विवच्छिताः विहोत्रा तथेव युना विधेकजन्मयी देवस्यातवितुपरिष्टुतिः जे वां ब्रह्मा पूर्व्यं नमो विश्लोका येतुपत्येव सूरेः शृण्वन्त विश्वे अमृतज बुद्धा आये धामान दिव्यानि तस्तुः यस्य प्रयाणमन्वन्न युद्धयद्देवा देवस्य महिमानमोजत यः पार्थिवान् विममेतयेतदोरजाग्रदेवज्जापितामाहित्वना देवाथवितप्रथोपयज्ञं प्रथोपयज्ञपादिम्बकाय दिव्यो गन्धर्वकेतपोकेतन्न पुनादवाचत्पतर्वाचन्न स्वदत इमन्नो देवतपितर्यज्ञं प्रणाज देवां व्यग्थकविदग्थत्राजितं धनजितग्सर्जितं ऋतास्तमग्समन्धयगायत्रेनारथन्धरं मृगद्गायत्र वर्तनि स्वाहा देवश्चत्वातवेश्चोर्बाहुभ्यां पोष्टात्ताभ्याम् आदधेगायत्रेणच्छन्दाङ्गरत्वत्प्रेतव्यादत्तादग्निं भोरेष्टामङ्गरत्वदाभार त्रयेष्टभेणच्छन्दाङ्गरस्वते अभ्रेरतिनार्यासित्वया वयमग्निङ्गसाखेमकनेतुं तदस्ताजगतेनच्छन्दाङ्गरस्वते अस्ताधजतपिता बिभ्रदभ्रग्हिरन्नये अग्नज्योतिरेण चाञ्जया पृथिव्याद्या भारदानट्टभेणच्छन्दाङ्गरस्वते प्रदोर्तं वाजन्नाद्रावरेट्टमनोसंवतम् दिवित जन्मा परममन्तरिक्षेतवनाभिप्रथिव्यामधिजोनिहृद् जाथाङ्गरातापं जपमत्पिण्यामे पृषण्वद् अग्निं वरन्तमत्मजं योगे योगे तवत्तारं वाजे वाजे अवामहे सखाजयन्द्रामोदये प्रतोर्वन्नेक्यावक्रामुनदत्ते रुद्रजगानापत्यं मयो भूरेहि पूर्वान्तरिक्षं वेगस्वत्तगो ज्योतिरभाजानकृण्वन्पोट्टादयुजातः पृथिव्यादत्तादग्निं भोरेष्टामङ्गरत्वदापार अग्निं भोरेष्टामङ्गरत्वदच्छेमोऽग्निं भोरेष्टामङ्गरत्वद्भारिज्यामः अन्वक्रुडतामग्रामज्ञतन्वहानिप्रथमो जातवेदाः अनुसूर्यस्य पुरुद्राचारत्वेरनुद्यापा पृथिवी आततन्था आगत्या वाञ्जध्वानग्रसर्वामृतोऽभिदोऽनुते अग्निङ्गदत्ते महदचक्षुरानदेकेडते आक्रम्य वाजन् पृथिवीमग्निमज्जरुजात्वं भूमेरवत्त्वाजनो ब्रूहयत्कनेमतं वयं जोऽस्ते पृष्टं पृथिवेदत्तमात्मान्तरिजग्गसमुद्रोजोनेः विख्याय चक्षुरात्मपितिष्टप्रसन्नतः उत्क्राम महते सौभागयात्मदत्तानाद्रविणोदवाजिन्न वयग्रस्यामदमतो पृथिव्याग्निं कणन्दौपत्ते अस्याः उदक्रमेन्द्रविणोदवाजर्वागच्छ लोकगतकृतं पृथिव्यां ततक्कणेमदुप्रदेकमग्निङ्गसोर्घाणाधिनाकामुत्तमम् आत्वादिकर्मिमनादागतेन प्रतिक्षयन्तं भुवानान विद्वा ऋतं तेरत्तवजातगन्धं वजट्टं नैरपदं धृतानम् आविश्वदप्रत्यञ्जं जघर्म रक्षदमनादज्योषद मर्यत्रयत्वगजप्रणो अग्निर्नाभिमचेदन्वाजपुराणः परिवाजपतिकविरग्निर्हव्यान्यक्रमेद तथद्रद्राणि दधुषे परित्वाग्नेपुरं वयं विप्रगतगस्य धीमहि षद्वरेणं दिवे दिवे भेत्तारं भङ्गुरवतां तमग्ने दिवे त्वमाचक्रणित्वमद्वत्त्वमत्मानत्परि तं वने अम्बत्तमोषदेव्यत्तं ऋणान् प्रपदे जायते दुतिः
देवचत्वेदप्रादवेच्चरार्बाहुभ्याम्बोट्टात्ताभ्याम् पृथिव्यादत्तादग्निम्बोरेच्चामङ्गरत्तत्खानामि ज्योतिष्पन्दं द्वाग्नेतुप्रदेकमजत्रेण भानुनादिद्यातम् शिवं प्रजाभ्योहिग्गदन्तं पृथिव्यादत्तादग्निम्बोरेच्चामङ्गरत्तत्खानामः अपां पृष्टमादयोनिरग्न्यास्तमुद्रमपि तप्पिण्वमानम् वर्धमानो महाजपुष्कारे दिवो मात्राजपरिम्ना प्रादत्वा सर्वाजत्तो वर्माजत्तोच्छद्रेव कुले बुभे वजत्वते संवादतां पदमग्निम्बोरेच्यं संवादताग्निर्विदा समेचे उरादात्मना अग्निमन्तर्भारिच्यन्ते ज्योतिष्पन्दमजत्रमिते परेच्योदविश्वभारथर्वात्त्वा प्रथमो निरामन्ततज्ञे त्वामग्ने पुष्कारादद्यथर्वा निरामन्तत मूर्ध्नो विद्वज्जवागतः तमुत्त्वादध्यङ्गजपुत्र एतेऽथर्वणः रुद्रहणं पुरन्दरं तमुत्त्वापात्यो वृषाथमेतेदस्युहन्तामं धनञ्जयगरणे सीताहोदच्चवो लोके जे गत्वान्ततया यज्ञगतो गतद्वयोनौ देवाभिर्देवान्नभिषायजाज्ञे बृहद्यजामाने वयोदाः यहोदा ओदृढदाने विदारन्त्वेषोदि दिवा आददसुदक्षाः अदब्धव्रतप्रमदर्वजट्टसहस्रं भरद्वते जग्वो अग्निः सङ्गतेरस्वमहा आशोचत्वते भवितामः विधुवमग्ने अर्षं यद्दप्रादत्तदरसतम् अपो देवीरुपादजमधोमदेरयक्ष्माय प्रजाभ्याः तासामात्तानादुज्येतमोषादयत् विप्लाः सन्ते वायुर्मादरिद्वादधातोत्तानाय हृदयं यद्विकत्तं यो देवानां चराधिप्राणतेन कस्मै देवपषाणचतुभ्यम् सुजातो ज्योतिरातकधर्मवरोतमातत्स्वाः पादोऽग्ने विश्वरो भग्नसंव्याजस्वविभावतो बुधोदष्टस्वध्वरावाणो देव्याधिया दृजयतापात बृहतो सक्वनराज्ञे जातुसत्तभिः ऊर्ध्वोषणा ऊतये दुष्टा देवो न दावित ऊर्ध्वो वाचत्तसरे दायसञ्जपर्वाहद्धर्विक्वजामहे अजातो गर्भोऽधिरोदश्चोरग्निर्चारुर्भृतवोषादेश क्षेत्रचतुःपरितमाग्रचक्तोन्प्रमातृभ्यो अधिकनिगतद्गाः शिरोभावभाज्यर्वन्न प्रेतर्भावषडतत्त्वमग्ने पुरेशवाहनः शिवोभावप्रजाभ्यो मानुषेभ्यस्तमङ्गिरः माद्यभावृथिवी अभिषोचेन्मान्तरिक्षं मावणत्पदेन् वैदोपादिकनकधन्नानादद्रातापद्वा वरन्नग्निं पोरेष्यं मापाद्यायोषपुर वृषाग्निं वृषाणं परं गपापाङ्गर्भगसमुद्रियम् आग्नाजाहि वेतज कृतग् सत्यमतग् सत्यमग्निं पोरेष्यामङ्गरस्त्वद्भारामः ओरादय प्रदे मोदद्वमग्निमेतग् शिवमाजन्तामभ्यत्राजुष्माः यच्चन् विद्वानैरामेवा निषेदन्नोपादुर्मतं जाहि ओषादय प्रदे गभ्येदपुष्पावते शिविप्पलाः अयं वो गर्भारुत्वय प्रत्यङ्गतस्तमासदते विपाचाद पृथुनाथोदानोपादस्यमेवाः सुशर्माणो बृहद्धर्मानज्यमग्नेरहग् सुखवस्य प्रणीतौ आपोहिष्टामजोपवस्ताना ऊर्जेदधन महेरणा आयक्षसे गोवशिवतामोरदत्तस्य पादयते गणाः उषतेरेव मातराः तस्मारङ्गमामवोजक्षया आयजन्वाथ आपो ओजनजादा जनः मित्रसङ्गसज्जापृथिवीं भूमिं सज्जोतिषातः सुजातं जातवेदसमयक्ष्मायत्वा सग्गसृजामि प्रजाभ्याः रुद्राः सग्गसज्जापृथिवीं भृगज्योतिषमेधिर तेषां भानुपदत्वयच्चक्रो देवेषु रोचते सग्गदट्टां वशोभिरुद्रयद्धिरये कर्मण्यामृतम् हस्ताभ्यां रुद्रेयं गत्वा तेने बाले क्रोणोदतां शने बाले दोकवर्धादो गुरेरासोपद साधुभ्यामुदते मक्षोकां दधदुस्तजोः कां क्रोणोदशक्त्या बाहुभ्यामुदे दुधिया
माता पुत्रं यतो भत्ते साग्निं पे भक्तगद्भा मकद्धिरोजपथा भत्ता कण्वन्तकायत्रयमच्छन्दादाङ्गरस्तद्ध्रुवादे पृथिव्याधि धारयामज प्रजाङ्गराजत्पोषं गौपत्यग्गसुवीर्यग् सजातान्यजमानाय रुद्रात्वा कण्वन्तत्रयट्टभयमच्छन्दादाङ्गरस्तद्ध्रुवात्सन्तरिक्रमति धारयामज प्रजाङ्ग राजत्पोषं गौपत्यग्गसुवीर्यग्गसदातान्यजमानाय आदित्यात्वा कण्वन्त जागादयनच्छन्दादाङ्गरस्तद्ध्रुवादिद्गौराजे धारयामज प्रजाङ्गराजत्पोषं गौपत्यग्गसुवीर्यग्गसदातान्यजमानाय विश्वत्वा देवावयित्वा नरा कण्वन्तानष्टभयनच्छन्दादाङ्गरस्तद्ध्रुवासिति सोऽति धारयामज प्रजाङ्गराजत्पोषं गौपत्यग्गसुवीर्यग्गसजातान्यजमानाय अदित्यैरास्त्रादे दृष्टेऽभिलं गृह्णातो श्रेयोगतियायत्सम्भोतान् सम्भान् ज्योतिष्मागस्ते गत्वानादवक्षस्तपन्नभितपन्नोचनारोचमानशोभन शोभमान कल्याणाः Yeah.
अथावस्ताधूपजन्तुकाचत्रेणच्छन्दसाङ्गरस्वद्रुद्रास्त्वाधूपजन्तत्रयष्टोभेणच्छन्दसाङ्गरस्वद् आदित्यास्त्वाधूपजन्तुजागतेनच्छन्दसाङ्गरस्वद्विश्वे अत्वादेवा वैश्वानरा धूपजन्तानट्टभेणच्छन्दसाङ्गरस्वद् इन्द्रास्ताधूपजत वरोणस्ताधूपजत विष्णस्ताधूपजतो अदेदत्वा देवे विश्वदे अव्यावति पृथिव्यादत्त अङ्गरस्वत्खानत्तवट देवानान्द्वापत्रे अर्देवेर्विश्वदे अव्यापतेः पृथिव्यादत्त अङ्गरस्वद्वादतुके दिषणास्त्वादेवेर्विश्वदे अव्यापतेः पृथिव्यादत्त अङ्गरस्वदभि अन्ततामुके रोत्रेत्वा देवेर्विश्वदे अव्यापतेः पृथिव्यादत्त अङ्गरस्वत्सापजन्तोके नात्वा देवेर्विश्वदे अव्यापतेः पृथिव्यादत्त अङ्गरस्वत्पाछन्दोके जनाजत्वाच्छिन्नपत्रा देवेर्विश्वदे अव्यापतेः पृथिव्यादत्त अङ्गरस्वत्पाछन्दोके मित्रस्य दर्शने ततोपो देवस्य दानधि जुम्नं जत्रावस्तमम् देवत्वादभितोद्वापदसुपानस्वङ्गुरिस्सो भागुरथदत्त्या अव्याथमाना पृथिव्यामासादिश आप्रणा पूर्णाहुतिमुत्तमाञ्जहुति सर्वं वै पूर्णाहुति सर्वमेवाप्नोति अथो यं वै पूर्णाहुति अस्यामेव प्रददत्तदे नारायणाय विद्महे वासुदेवाय धीमहे तन्नो विष्णु प्रचोदया महादेव्ये च विद्महे विष्णुभद्रे च धीमहि तन्नो लक्ष्मी प्रचोदया स्वाहा।
श्री पद्मावती देव्यै नमः। ॐ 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 श्री पद्मावती देव्यै नमः। Yeah.